चरकसंहिता सूत्रस्थानं सप्तदशोऽध्यायः। कियन्तः शिरसीयः। अथातः कियन्तः शिरसीयमध्यायं व्याख्यास्यामः इति स्माह भगवान् आत्रेयः। कियन्तः शिरसि प्रोक्ता रोगा हृदि च देहिनां कति चाप्यनिलादीनां रोगा मानविकल्पजाः। क्षयाः कति समाख्याताः पीडकाः कति चानघ। गतिः कतिविधा चोक्ता दोषाणां दोषसूदन। हुताशवेशस्य वचस्तच्छ्रुत्वा गुरुरब्रवीत् पृष्टवानसि यत् सौम्य तन्मे शृणु सविस्तरम्। दृष्टाः पञ्च शिरोरोगाः पञ्चैव हृदयामयाः व्याधीनां ह्यधिका षष्टिर्दोषमानविकल्पजा। दशाष्टौ च क्षयाः सप्त पीडका माधुमेहिकाः दोषाणां त्रिविधा चोक्ता गतिर्विस्तरतः शृणु। सन्धारणाद् दिवा स्वप्नाद् रात्रौ जागरणान् मदात् उच्चैर्भाष्यादवश्यायात् प्राग्वातादतिमैथुनात् गन्धादसात्म्यादाघ्राताद् रजोधूमहिमातपात् गुर्वम्लहरितादानादतिशीताम्बुसेवनात् शिरोभिघाताद् दुष्टामाद् रोदनाद् बाष्पनिग्रहात् मेघागमान्मनस्तापाद् देशकालविपर्ययात् वातादयः प्रकुप्यन्ति शिरस्यस्रञ् च दुष्यति ततः शिरसि जायन्ते रोगा विविधलक्षणाः। प्राणाः प्राणभृतां यत्र श्रिताः सर्वेन्द्रियाणि च यदुत्तमाङ्गमङ्गानां शिरस्तदभिधीयते। अर्धावभेदको वा स्यात् सर्वं वा रुज्यते शिरः प्रतिश्यामुखनासाक्षि कर्णरोगशिरोभ्रमाः। अर्दितं शिरसः कंपो गलमन्याहनुग्रहः विविधाश्चापरे रोगा वातादिकृमिसम्भवाः। पृथग्दिष्टास्तु ये पञ्च सङ्ग्रहे परमर्षिभिः शिरोगदांस्तां शृणु मे यथा स्वैर्हेतुलक्षणैः। उच्चैर्भाष्यातिभाष्याभ्यां तीक्ष्णपानात् प्रजागरात् शीतमारुतसंस्पर्शाद् व्यवायाद् वेगनिग्रहात् उपवासादभिघाताद् विरेकाद् वमनादति बाष्पशोकभयत्रासाद् भारमार्गातिकर्षणात् शिरोगताः शिरावृद्धो वायुराविश्य कुप्यति ततः शूलं महत्तस्य वातात् समुपजायते। निस्तुद्येते भृशं शङ्खौ घाटा संभिद्यते तथा सभ्रूमध्यं च तपतीवातिवेदनम्। वध्येते स्वनतः श्रोत्रे निष्कृष्येते इवाक्षिणी घूर्णतीव शिरः सर्वं सन्धिभ्य इव मुच्यते। स्फुरत्यतिशिराजालं स्तभ्यते च शिरोधरा स्निग्धोष्णमुपशेते च शिरोरोगे नीलात्मके। कट्वम्ललवणक्षारमद्यक्रोधातपानलैः पित्तं शिरसि सन्दुष्टं शिरोरोगाय कल्पते। दह्यते रुज्यते तेन शिरः शीतं सुषूयते दह्येते चक्षुषी तृष्णा भ्रमः स्वेदश्च जायते। आस्यासुखैः स्वप्नसुखैर्गुरुस्निग्धातिभोजनैः श्लेष्मा शिरसि सन्दुष्टः शिरोरोगाय कल्पते। शिरो मन्दरुजन्तेन सुप्तं स्तिमितभारिकं भवत्युत्पद्यते तन्द्रा तथालस्यमरोचकः। वाताच्छूलं भ्रमः कंपः पित्तात् दाहो मदस्तृषा कफाद्गुरुत्वं तन्द्रा च शिरोरोगे त्रिदोषजे। तिलक्षीरगुडाजीर्णपूतिसङ्कीर्णभोजनात् क्लेदोऽसृक्कफमांसानां दोषलस्योपजायते। ततः शिरसि संक्लेदात् कृमयः पापकर्मणः जनयन्ति शिरोरोगै जाता बीभत्सलक्षणम्। व्यधच्छेदरुजाकण्डुशोफदौर्गत्यदुःखितं कृमिरोगातुरं विद्यात् कृमीणां दर्शनेन च। शोकोपवासव्यायामरूक्षशुष्काल्पभोजनैः वायुराविश्य हृदयै जनयत्युत्तमां रुजम्। वेपथुर्वेष्टनं स्तम्भः प्रमोहः शून्यतादरः हृदि वातातुरे रूपै जीर्णे चात्यर्थवेदना।
उष्णाम्ललवणक्षारकटुकाजीर्णभोजनैः मद्यक्रोधातपैश्चाशु हृदि पित्तं प्रकुप्यति। हृद्दाहस्तिक्तता वक्त्रे तिक्ताम्लोद्गिरणं क्लमः तृष्णामूर्च्छाभ्रमः स्वेदः पित्तहृद्रोगलक्षणम्। अत्यादानं गुरुस्निग्धमचिन्तनमचेष्टनं निद्रासुखै चाभ्यधिकं कफहृद्रोगकारणम्। हृदयं कफहृद्रोगे सुप्तं स्तिमितभारिकं तन्द्रारुचिपरीतस्य भवत्यश्मावृतं यथा। हेतुलक्षणसंसर्गादुच्यते सान्निपातिकः हृद्रोगः कष्टदः कष्टसाध्य उक्तो महर्षिभिः। त्रिदोषजेतुर्हृद्रोगे यो दुरात्मा निषेवते। तिलक्षीरगुणादीनि ग्रन्थिस्तस्योपजायते मर्मैकदेशे संक्लेदं रसश्चास्योपगच्छति। संक्लेदात् क्रिमयश्चास्य भवन्त्युपहतात्मनः मर्मैकदेशे ते जाताः सर्पन्तो भक्षयन्ति च। तुद्यमानं सहृदयं सूचीभिरिव मन्यते छिद्यमानै यथा शस्त्रैर्जातकण्डूं महारुजम्। हृद्रोगं कृमिजन्त्वेतैर्लिङ्गैर्बुद्ध्वा सुदारुणं त्वरेतजेतुं तं विद्वान् विकारं शीघ्रकारिणम्। द्विल्बणैकोल्बणैः षट्स्युर्हीनमध्याधिकैश्च षट् समश्चैको विकारास्ते सन्निपातास्त्रयोदश। संसर्गे नवषट्तेभ्य एकवृद्ध्या समैस्त्रयः पृथक्त्रयश्च तैर्वृद्धैर्व्याधयः पञ्चविंशतिः। यथा वृद्धैस्तथा क्षीणैर्दोषैः स्युः पञ्चविंशतिः। वृद्धिक्षयकृतश्चान्यो विकल्प उपदेक्ष्यते। वृद्धिरेकस्य समता चैकस्यैकस्य संक्षयः द्वन्द्ववृद्धिः क्षयश्चैकस्यैकवृद्धिर्द्वयोः क्षयः। प्रकृतिस्थं यदा पित्तं मारुतः श्लेष्मणः क्षये स्थानादादाय गात्रेषु यत्र यत्र विसर्पति तदा भेदश्च दाहश्च तत्र तत्रानवस्थितः गात्रदेशे भवत्यस्य श्रमो दौर्बल्यमेव च। प्रकृतिस्थं कफं वायुः क्षीणे पित्ते यदा बली कर्षेत्कुर्यात् तदा शूलं सशैत्यस्तंभगौरवम्। यदानिलं प्रकृतिगं पित्तं कफपरिक्षये संरुणद्धि तदा दाहः शूलै चास्योपजायते। श्लेष्माणं हि समं पित्तं यदा वातपरिक्षये सन्निरुन्ध्यात् तदा कुर्यात् सतन्द्रा गौरवैज्वरम्। प्रवृद्धो हि यदा श्लेष्मा पित्ते क्षीणे समीरणं रुन्ध्यात् तदा प्रकुर्वीत शीतकं गौरवं रुजम्। समीरणे परिक्षीणे कफः पित्तं समत्वगं कुर्वीत सन्निरुन्धानो मृद्वग्नित्वं शिरोग्रहम्। निद्रान्तन्द्रां प्रलापै च हृद्रोगं गात्रगौरवं नखादीनाय च पीतत्वं ष्ठीवनं कफपित्तयोः। हीनवातस्य तु श्लेष्मा पित्तेन सहितश्चरन् करोत्यरोचकापाकौ सदनं गौरवं तथा। हृल्लासमास्यश्रवणं पाण्डुतान् दूयनं मदं विरेकस्य च वैषम्यं वैषम्यमनलस्य च। हीनपित्तस्य तु श्लेष्मा मारुतेनोपसंहितः स्तम्भं शैत्यै च तोदै च जनयत्यनवस्थितम्। गौरवं मृदुतामग्नेर्भक्ताश्रद्धां प्रवेपनं नखादीनाय च शुक्लत्वं गात्रपारुष्यमेव च। मारुतस्तु कफे हीने पित्तै च कुपितं द्वयम् करोति यानि लिङ्गानि शृणुतानि समासतः। भ्रममुद्वेष्टनं तोदन् दाहं स्फुटनवेपने अङ्गमर्दं परीशोषन् दूयनं धूपनं तथा। वातपित्तक्षये श्लेष्मा स्रोतांस्यपि दधद्भृशं चेष्टाप्रणाशं मूर्छायै च वाक्सङ्गै च करोति हि। वातश्लेष्मक्षये पित्तं देहौजः संशयच्चरेत् ग्लानिमिन्द्रियदौर्बल्यं तृष्णां मूर्च्छां क्रियाक्षयम्।
पित्तश्लेष्मक्षये वायुर्मर्माण्यति निपीडयन् प्रणाशयति संज्ञाय च वेपयत्यथवा नरम्। दोषाः प्रवृद्धा स्वलिङ्गं दर्शयन्ति यथा बलं क्षीणा जहति लिङ्गं स्वं समाः स्वं कर्म कुर्वते। वातादीनां रसादीनां मलानामोजसस्तथा क्षयास्तत्रानिलादीनामुक्तं संक्षीणलक्षणम्। घट्टते सहते शब्दं नोच्चैर्द्रवति शूल्यते हृदयं ताम्यति स्वल्पचेष्टस्यापि रसक्षये। परुषा स्फुटिताम्लाना त्वग्रूक्षा रक्तसंक्षये मांसक्षये विशेषेण स्फिग्रीवोदरशुष्कता। सन्धीनां स्फुटनं ग्लानिरक्ष्णोरायास एव च लक्षणं मेदसि क्षीणे तनुत्वयि चोदरस्य च। केशलोमनखश्मश्रु द्विजप्रपतनं श्रमः ज्ञेयमस्ति क्षये लिङ्गं सन्धिशैथिल्यमेव च। शीर्यन्त इव चास्थीनि दुर्बलानि लघूनि च प्रततं वातरोगिणि क्षीणे मज्जनि देहिनाम्। दौर्बल्यं मुखशोषश्च पाण्डुत्वं सदनं श्रमः क्लैब्यं शुक्राविसर्गश्च क्षीणशुक्रस्य लक्षणम्। क्षीणे शकृतिचान्त्राणि पीडयन्निव मारुतः रूक्षस्योन्नमयन् कुक्षिन्तिर्यगूर्ध्वं च गच्छति। मूत्रक्षये मूत्रकृच्छ्रं मूत्रवैवर्ण्यमेव च पिपासा बाधते चास्य मुखं च परिशुष्यति। मलायनानि चान्यानि शून्यानि च लघूनि च विशुष्काणि च लक्ष्यन्ते यथा स्वं मलसंक्षये। बिभेति दुर्बलो भीक्ष्णं ध्यायति व्यथितेन्द्रियः दुश्छायो दुर्मना रूक्षः क्षामश्चैवौजसः क्षये। हृदि तिष्ठति यच्छुद्धं रक्तमीषत्सपीतकम् ओजः शरीरे सङ्ख्यातं तन्नाशान्ना विनश्यति। प्रथमै जायते ह्योजः शरीरेऽस्मि शरीरिणां सर्पिर्वर्णं मधुरसंलाजगन्धि प्रजायते। भ्रमरैः फलपुष्पेभ्यो यथा सम्भ्रियते मधु तद्वदोजः स्वकर्मभ्यो गुणैः सम्भ्रियते नृणाम्। व्यायामोनशनै चिन्ता रूक्षाल्पप्रमिताशनं वातातपौ भयं शोको रूक्षपानं प्रजागरः। कफशोणितशुक्राणां मलानाय चातिवर्तनं कालो भूतोपघातश्च ज्ञातव्याः क्षयहेतवः। गुरुस्निग्धाम्ललवणान्यतिमात्रं समश्नतां नवमन्नै च पानै च निद्रामास्या सुखानि च। त्यक्तव्यायामचिन्तानां संशोधनमकुर्वतां श्लेष्मापित्तै च मेदश्च मांसै चातिप्रवर्धते। तैरावृतगतिर्वायुरोज आदाय गच्छति यदा बस्तिं तदा कृच्छ्रो मधुमेहः प्रवर्तते। समारुतस्य पित्तस्य कफस्य च मुहुर्मुहुः दर्शयत्याकृतिं गत्वा क्षयमाप्यायते पुनः। उपेक्षयास्य जायन्ते पीडकाः सप्तदारुणाः मांसलेष्ववकाशेषु मर्मस्वपि च सन्धिषु। शराविका कच्छपिका जालिनी सर्षपी तथा अलजी विनताख्या च विद्रधी चेति सप्तमी। अन्तोन्नता मध्यनिम्ना श्यावा क्लेदरुगन्विता शराविका स्यात् पीडका शरावाकृति संस्थिता। अवगाढार्तिनिस्तोदा महावास्तुपरिग्रहा श्लक्ष्णा कच्छपपृष्ठाभा पीडका कच्छपीमता। स्तब्धा शिरा जालवती स्निग्धास्रावा महाशया रुजा निस्तोदबहुला सूक्ष्मच्छिद्रा च जालिनी। पीडका नातिमहती क्षिप्रपाका महारुजा सर्षपी सर्षपाभाभिः पीडकाभिश्चिता भवेत्। दहति त्वचमुत्थाने तृष्णामोहज्वरप्रदा विसर्पत्यनिशन् दुःखाद् दहत्यग्निरिवालजी।
अवगाढरुजा क्लेदा पृष्ठे वाप्युदरेऽपि वा महती विनता नीला पीडका विनतामता। विद्रधिन् द्विविधामाहुर्बाह्यामाभ्यन्तरीं तथा बाह्या त्वक्स्नायुमांसोत्था कंडराभा महारुजा। शीतकान्न विदाह्युष्ण रूक्ष शुष्कातिभोजनात् विरुद्धाजीर्णसंक्लिष्ट विषमासात्म्यभोजनात् व्यापन्न बहुमद्यत्वाद् वेगसन्धारणाच्छ्रमात् जिह्मव्यायामशयनादतिभाराध्वमैथुनात् अन्तःशरीरे मांसाश्रुगाविशन्ति यदा मलाः तदा संजायते ग्रन्थिर्गम्भीरस्थः सुदारुणः। हृदये क्लोम्नि यकृति प्लीह्नि कुक्षौ च वृक्कयोः नाभ्यां वंक्षणयोर्वापि बस्तौ वा तीव्रवेदनः। दुष्टरक्तातिमात्रत्वात् स वै शीघ्रं विदह्यते ततः शीघ्रविदाहित्वात् विद्रधीत्यभिधीयते। व्यधच्छेदभ्रमाणाः शब्दस्फुरणसर्पणैः वातिकीं पैत्तिकीं तृष्णा दाहमोहमदज्वरैः जृम्भोत्क्लेशारुचिस्तम्भशीतकैः श्लैष्मिकीं विदुः सर्वासु च महच्छूलं विद्रधीषूपजायते। शस्त्रास्त्रैर्भिद्यत इव चोल्मुखैरिव दह्यते विद्रधी व्यम्लता याता वृश्चिकैरिव दश्यते। तनुरूक्षारुणं श्यावं फेनिलं वातविद्रधी तिलमाशकुलत्थोदसन्निभं पित्तविद्रधी। श्लैष्मिकी स्रवति श्वेतं पिच्छिलं बहलं बहु लक्षणं सर्वमेवैतद् भजते सान्निपातिकी। अथासां विद्रधीनां साध्यासाध्यत्वविशेषज्ञानार्थं स्थानकृतं लिङ्गविशेषमुपदेक्ष्यामः। तत्र प्रधानमर्मजायां विद्रद्ध्यां हृद्घट्टनतमकप्रमोहकासश्वासाः क्लोमजायां पिपासामुखशोषगलग्रहाः यकृज्जायां श्वासः प्लीहजायामुच्छ्वासोपरोधः कुक्षिजायां कुक्षिपार्श्वान्तरांशशूलं वृक्कजायां पृष्ठकटिग्रहः नाभिजायां हिक्का वंशणजायां सक्थिसादः बस्तिजायां कृच्छ्रपूतिमूत्रवर्चस्त्वं चेति। पक्वप्रभिन्नासूर्ध्वजासु मुखात् स्रावः स्रवति अधोजासु गुदात् उभयतस्तु नाभिजासु। आसां हृन्नाभिबस्तिजाः परिपक्वाः सान्निपातिकी च मरणाय शेषाः पुनः कुशलमाशुप्रतिकारिणै चिकित्सकमासाद्य उपशाम्यन्ति। तस्मादचिरोत्थितां विद्रधीं शस्त्रसर्पविद्युदग्नितुल्यां स्नेहविरेचनैराश्वेवोपक्रमेत् सर्वशो गुल्मवच्चेति। भवन्ति चात्र विना प्रमेहमप्येता जायन्ते दुष्टमेधसः तावच्चैता न लक्ष्यन्ते यावद्वास्तुपरिग्रहः। शराविका कच्छपिका जालिनी चेति दुःसहाः जायन्ते ता ह्यतिबलाः प्रभूतश्लेष्ममेधसः। सर्षपी चालजी चैव विनता विद्रधी च याः साध्याः पित्तोल्बणास्तास्तु सम्भवन्त्यल्पमेधसः। मर्मस्वंसे गुदे पाण्योः स्तने सन्धिषु पादयोः जायन्ते यस्य पीडकाः स प्रमेही न जीवति। तथान्याः पीडकाः सन्ति रक्तपीतासितारुणाः पाण्डुराः पाण्डुवर्णाश्च भस्माभा मेचकप्रभाः। मृद्वश्च कठिनाश्चान्याः स्थूलाः सूक्ष्मास्तथापराः मन्दवेगा महावेगाः स्वल्पशूला महारुजः। ता बुद्ध्वा मारुतादीनां यथास्वैर्हेतुलक्षणैः ब्रूयादुपचरेच्चाशु प्रागुपद्रवदर्शनात्। त्रुट्श्वासमांससङ्कोथ मोहहिक्का मदज्वराः
विसर्पमर्मसंरोधाः पीडकानामुपद्रवाः क्षयस्थानै च वृद्धिश्च दोषाणां त्रिविधा गतिः ऊर्ध्वै चाधश्च तिर्यक् च विज्ञेया त्रिविधा परा त्रिविधा चापरा कोष्ठशाखा मर्मास्थिसन्धिषु इत्युक्ता विधिभेदेन दोषाणां त्रिविधा गतिः चयप्रकोपप्रशमाः पित्तादीनाय यथाक्रमं भवन्त्येकैकशः षट्सु कालेष्वभ्रागमादिषु गतिः कालकृता चैषा चयाद्या पुनरुच्यते गतिश्च द्विविधा दृष्टा प्राकृती वैकृती च या पित्तादेवोष्मणः पक्तिर्नराणामुपजायते तच्च पित्तं प्रकुपितं विकारान् कुरुते बहून् प्राकृतस्तु बलं श्लेष्मा विकृतो मल उच्यते स चैवौजः स्मृतः काये स च पाप्मोपदिश्यते सर्वा हि चेष्टा वातेन स प्राणः प्राणिनां स्मृतः तेनैव रोगा जायन्ते तेन चैवोपरुध्यते नित्यं सन्निहितामित्रं समीक्ष्यात्मानमात्मवान् नित्यं युक्तः परिचरेदिच्छन्नायुरनित्वरम् तत्र श्लोकौ शिरोरोगाः सहृद्रोगा रोगा मानविकल्पजाः क्षयाः सपीडकाश्चोक्ता दोषाणां गतिरेव च कियन्तः शिरसीयेऽस्मिन्नध्याये तत्त्वदर्शिना ज्ञानार्थं भिषजाय चैव प्रजानाय च हितैषिणा इत्यग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते श्लोकस्थाने कियन्तः शिरसीयो नाम 17 अध्यायः।